हरिः ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 33तमं दिनम्। अत्र गतकक्षायां वयम् आदेशविधानं दृष्टवन्तः। यदि एकोऽपि आदेशः भवति चेत् सः आदेशः स्थानिनः कस्मिन् स्थाने सः आदेशः भवति इति ज्ञातवन्तः। तत्र 4 सूत्राणि वयं दृष्टवन्तः। अलोन्त्यस्य, ङिच्छ, आदेः परस्य, अनेकाल्शित् सर्वस्य। तद्वदेव अग्रे 3 गोसम्बद्ध सूत्राणि अपि दृष्टवन्तः, यत्र प्रकृतिभावः प्रवर्तते। अत्र सर्वत्र विभाषा गोः अवङ्स्फोटायनस्य इन्द्रे च एवं 3 सूत्राणि वयं दृष्टवन्तः। आहत्य 7 सूत्राणि वयं गतकक्षायां दृष्टवन्तः। अत्र आदेशविधानम् इति चेत् यत्र एकाक्षरस्थानी अथवा एकाक्षर आदेशः भवति तत्र क्लेशः नास्ति, साक्षात् स्थानिनः स्थाने आदेशः भवति। परन्तु यत्र स्थानिनि अनेकानि अक्षराणि भवन्ति तत्रैव क्लेशः भवति। तत्र सः आदेशः कस्मिन् स्थाने इत्युक्ते स्थानिनः आदौ भवति वा, मध्ये भवति वा, अन्ते भवति वा, सम्पूर्णस्य स्थानिनः स्थाने भवति वा इति प्रश्नः भवति। तत्रैव आदेशविधानम् इत्यत्र 4 सूत्राणि अस्माभिः पठितानि। तैः ज्ञातं कथम् आदेशविधानं भवति इति। इदानीम् अत्र शास्त्रे 3 आदेशविधानं भवितुम् अर्हति। आदेशः स्थानिनः अन्तिमवर्णस्य स्थाने सर्वदा भवति। अयमेकः प्रकारः। द्वितीयः प्रकारः यत्र आदेशः स्थानिनः आदिवर्णस्य स्थाने भवति। तृतीयप्रकारे आदेशः सम्पूर्णस्य स्थानिनः स्थाने सः आदेशः भवति इति दृष्टवन्तः। तत्र प्रथमप्रकारस्य सूत्रद्वयम् अलोन्त्यस्य इति एकं सूत्रं, ङिच्छ इति अपरं सूत्रम्। अत्र अलोन्त्यस्य इत्यनेन यः कोऽपि आदेशः भवतु, सः आदेशः सर्वदा स्थानिनः अन्तिम अल् वर्णस्य स्थाने सः आदेशः भवति इति ज्ञातं। तत्र उदाहरणं तदादिनामः इत्यनेन सूत्रेण विधीयमानः अकारादेशः तद् शब्दस्य अन्तिमवर्णस्य स्थाने दकारस्थाने सः आदेशः भवति। तेन त अ इति स्थितिः। तद्वदेव अग्रे ङिच्छ इति एतत् सूत्रमपि दृष्टवन्तः। एतत् सूत्रम् अग्रे उच्यमानस्य सूत्रस्य अपवादसूत्रम्। अतः अत्र साक्षात् अलोन्त्यस्य इत्यनेन तस्य अन्वयः नास्ति। अत्र अलोन्त्यस्य इत्यनेन सर्वस्य आदेशस्य अपि अन्त्यस्य स्थाने विधानम् इति तत्र उक्तं भवति। अतः अलोन्त्यस्य इत्येतत् सूत्रम् औत्सर्गिकसूत्रं भवति। अत्र ङिच्छ इत्येतत् सूत्रम् अग्रे उच्यमानस्य अपवादसूत्रम्। अतः ङिच्छ इत्यनेन किम् उच्यते, यदि आदेशे ङित् वर्णः भवति चेत् तदानीं तादृशः आदेशः अपि अलोन्त्यस्य इतिवत् तत्र अन्तिम अल् स्थाने एव सः आदेशः विधीयते इति उक्तं। तत्र उदाहरणं वृद्धजाया इत्यत्र जायायाः णिङ् आदेशः भवति। अयं णिङ् आदेशः ङित् आदेशः अस्ति, तेन अन्तिमस्थाने भवति। तेन जाय् नि अनन्तरं जानि इति रूपम्। तत्र द्वितीयप्रकारे आदेः परस्य। अत्र यत्र यत्र आदेशः पररूपस्य अथवा परशब्दस्य कृते भवति तादृशः आदेशः सर्वदा परशब्दस्य वा पररूपस्य वा आदिमवर्णस्थाने भवति इत्यपि ज्ञातं। तत्र उदाहरणं सम् अप् इत्यत्र यत्र यत्र अप्शब्दः उपसर्गात् परं भवति तत्र अप्शब्दस्य ईत् आदेशः भवति इति नियमः। तेन सः ईत् आदेशः पररूपस्य अप्शब्दस्य भवति इति कारणेन परशब्दस्य अप्शब्दस्य आदिमस्य वर्णस्य अकारस्य स्थाने
ईत् भवति तेन सम् ईप् इति स्थितिः तत्र समीप् प्लस् तत्र बहुरी समासे अकारः तत्र युज्यते तेन समीप इति रूपसिद्धिं दृष्टवन्तः तत्र संगताः आपः यत्र इति विग्रहवाक्यं भवति अग्रे अन्तिमप्रकारे तत्र अनेकाल्शित् सर्वस्य इत्यनेन यत्र आदेशे अनेके वर्णाः भवन्ति अथवा आदेशे षित् वर्णः अथवा आदेशे शकारः यदि इत् संज्ञकः भवति तादृशः आदेशः स्थानिनः सम्पूर्णस्य स्थाने भवति इति दृष्टं तत्र उदाहरणम् अस् इत्यस्मात् त्वा प्रत्यये कृते तत्र अस् धातोः भू आदेशः भवति इति नियमः तत्र भू इत्यत्र अनेक वर्णाः सन्ति भकारः ऊकारः इत्येवम् अतः अनेकाल् आदेशः इति कारणेन सः भू आदेशः अस् इति सम्पूर्णस्य स्थाने भवति तेन अकार सकारयोः उभयोः स्थाने अपि भू आदेशः भवति तेन भूत्वा भूत्वा इति रूपम् अग्रे षिदादेशस्य उदाहरणम् इदं ह इत्यत्र इदं शब्दस्य इष् आदेशः भवति तत्र पुनः इष् आदेशे शकारः इत् संज्ञकः वर्तते तेन इकारः एव अवशिष्यते अत्र षिदादेशः इति कारणेन इदमस्य सम्पूर्णस्य शब्दस्य तत्र आदेशः भवति तेन इह इति रूपम् अत्र ङिच्छ इत्येतत् सूत्रम् अनेकाल्शित् सर्वस्य इत्यस्य अपवादसूत्रं भवति यतः ङिच्छ इत्यनेन ङिदादेशस्य अन्त्यादेशविधानम् उक्तं वर्तते परन्तु सः ङिदादेशः सर्वदा अनेकाल एव भवति अतः अनेकाल्शित् सर्वस्य इत्यस्य अपवादसूत्रमेव ङिच्छ इति अस्तु एतत् स्पष्टम् इति मन्ये वयम् अग्रे चरामः तत्र त्रीणि सूत्राणि वयं दृष्टवन्तः अवङ् स्फोटायनस्य इति तत्र अवङ् इति आदेशः तत्र ङकारः इत् संज्ञकः इति कारणेन तत्र ङिच्छ इत्यनेन अन्त्यस्य आदेशः भवति तेन गो शब्दस्य ओकारस्य एव अयम् आदेशः भवति तेन गो अग्रम् इत्यत्र गवाग्रम् इति भवति पुनः गो ओदनम् इत्यत्रापि गवोदनम् इति गवौदनम् इति रूपं भवति पुनः तत्र द्वितीयं सूत्रं दृष्टवन्तः इन्द्रेच्छ इति तत्र इन्द्रशब्दपरे अपि गोशब्दस्य अवङ्गादेशः भवति सः अवङ्गादेशः नित्यं भवति इत्यपि वयं दृष्टवन्तः अत्र उदाहरणं गो इन्द्र इत्यत्र गो गकार अवङ् इन्द्र इत्यत्र गवेन्द्र इति रूपं भवति एतावत्पर्यन्तं वयं गतकक्षायां वयं दृष्टवन्तः एकवारम् अद्य मूलपाठं दृष्ट्वा वयम् अग्रे चरामः अस्तु एङः पदान्तादति एतावत्पर्यन्तं वयं गतमूलपाठपठने दृष्टवन्तः इदानीं सर्वत्र विभाषा गोः इत्यस्मात् आरभामहे तत्र सर्वत्र विभाषा गोः तत्र व्याख्या एवं वर्तते लोके वेदे च एङन्तस्य गोः अतीव प्रकृतिभावः पदान्ते पदान्ते गोशब्दस्य अतिपरे प्रकृतिभावः भवति कुत्र लोके तथा वेदे अत्र एङन्तस्य गोशब्दस्य अतः अत्र उदाहरणं गो अग्रं गोग्रं यदि अत्र विकल्पेन वर्तते इति कारणेन प्रकृतिभावे गो अग्रं यदि प्रकृतिभावः न भवति तदानीं तत्र एङः पदान्तादति इत्यनेन गोग्रम् इति रूपम् पुनः अत्र एङन्तस्य गोः एव प्रकृतिभावः विकल्पेन भवति अत्र अनेगन्तस्य गोः अत्र प्रकृतिभावः एव नैव भवति तत्र उदाहरणं चित्रग्वघ्रम् इति दृष्टवन्तः यतः चित्रगु इति शब्दरूपं तत्र गोशब्दः ईङन्तः नास्ति पुनः पदान्ते किम् इति चेत् यत्र गोः इति षष्ठी विभक्ति रूपे गो प्लस् अस् इत्यत्र
गोशब्दस्य पदत्वं नास्ति इति कारणेन तत्र प्रकृतिभावः नैव भवति, तेन गोः इति रूपम् एतदपि वयं दृष्टवन्तः। अग्रे अलोन्त्यस्य अत्र आदेशविधाने 4 सूत्राणि वयं दृष्टवन्तः। तेषु सूत्रद्वयमेव अस्माकं पाठ्यक्रमे वर्तते। अलोन्त्यस्य पुनः आदेः परस्य, क्षम्यताम्, अनेकाल्शित् सर्वस्य निच्च एवं सूत्रद्वयं वर्तते। अत्र अलोन्त्यस्य आदेः परस्य एतत् सूत्रद्वयम् अस्माभिः ज्ञानार्थं पठितम् अत्र, परन्तु एतत् सूत्रद्वयमपि अग्रिमप्रकरणेषु अस्माभिः पठिष्यते पुनः। अतः अत्र अलोन्त्यस्य इत्यत्र विवरणं किम् इष्यते चेत् तत्र षष्ठिनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। यदि यत्र षष्ठिनिर्देशः भवति तस्य निर्दिष्टस्य शब्दस्य अन्त्यस्य अल् स्थाने आदेशः भवति इति तत्र विवरणम्। पुनः आदेः परस्य इत्यत्र परस्य यद् विहितं तत् तस्य आदेः बोध्यम्। यत्र यत्र आदेशः परस्य शब्दरूपस्य विधीयमानः भवति सः आदेशः तस्य आदेः भवति इति ज्ञातव्यम् इति अर्थः। पुनः अलोन्त्यस्य इत्यस्य अपवादः, अत्र अलोन्त्यस्य इत्यस्य अपवादः भवति। पुनः अत्र अनेकाल्शित् सर्वस्य, अत्र लघुसिद्धान्तकौमुद्याम् एतादृशमेव उक्तमस्ति इति प्राप्ते ङिच्च, अत्र ङिच्च इत्यत्र ङिद् अनेकाल् अपि अन्त्यस्य एव स्यात्। अत्र अनेकाल्शित् सर्वस्य इत्यनेन ङिदादेशः अनेकाल् अस्ति इति दृष्ट्वा अनेकाल्शित् सर्वस्य इत्यनेन सर्वस्य आदेशः भवति इत्येवं प्राप्ते, परन्तु ङिच्छ इति सूत्रेण ङित् अनेकाल् अस्ति चेदपि अन्त्यस्य एव भवति इति तत्र उच्यते। अतः ङिदनेकालप्यन्त्यस्यैव स्यात्। पुनः अत्र अवङ् स्फोटायनस्य तत्र पदान्ते एङन्तस्य गोः अवङ् वा अचि, अत्र गोः एङन्तस्य गोः शब्दस्य अचिपरे पदान्ते अचिपरे अवङ् आदेशः वा भवति इति अत्र उक्तम्। तेन अत्र गवाग्रं गोग्रम् इति रूपद्वयं दृष्टवन्तः। पुनः पदान्ते इति किमर्थम् चेत् तत्र गवि इत्यत्र गोशब्दः, तत्र गोशब्दस्य पदत्वं नास्ति, तेन तत्र अवङ् आदेशः न भवति, तेन तत्र अवादेशः एव भवति, अतः गवि इति रूपम्। पुनः इन्द्रे च इत्येतदपि दृष्टवन्तः। तत्र गोरवङ् स्यादिन्द्रे, गोः अवङ् आदेशः स्यात् इन्द्रशब्दे परे इति अर्थः। तत्र पुनः उदाहरणं गवेन्द्रः इति। अतः एतावत् पर्यन्तं वयं गतकक्षायां दृष्टवन्तः। इदानीं तत्र पुनः 7 सूत्राणि समाप्तानि। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।